श्रीमान वेंकटनाथार्यः कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्तां सदा हृदि स्वसंकल्प कलाकल्पैरायुधैरायुधेश्वरः जुष्टषोडशभिर्दिव्यैर्जुषतां वः परः पुमान् स्वसंकल्प कलाकल्पैरायुधैरायुधेश्वरः जुष्टषोडशभिर्दिव्यैर्जुषतां वः परः पुमान् यदा यत्तं जगच्चक्रं कालचक्रं च शाश्वतम् पातु वस्तत्परं चक्रं चक्ररूपस्य चक्रिणः यत्प्रसूतिशतैरासन् रुद्राः परशुलाञ्छनाः स दिव्यो हेति राजस्य परशुः परिपातु वः हेलया हेति राजेन यस्मिन् दैत्याः समुद्धृते शकुन्ता इव धावन्ति सकुन्तः पालयेतवः दैत्यदानवमुख्यानाम् दण्ड्यानाम् येन दण्डनम् हेति दण्डेश दण्डोऽसौ भवताम् दण्डयेद्विषः अनन्यान्वयभक्तानाम् रुन्धनाशामतङ्गजान् अनङ्कुशविहारो वः पातु हेतीश्वराङ्कुशः सम्भूयः शलभायन्ते यत्र पापानि देहिनाम् स पातु शतवक्त्राग्निहेतिर्हेतीश्वरस्य वः अविद्याम् स्वप्रकाशेन विद्यारूपश्छिनत्ति यः स सुदर्शननिस्त्रिंशः सौतुवस्तत्त्वदर्शनम् क्रियाशक्तिगुणो विष्णोर्यो भवत्यतिशक्तिमान् अकुण्ठशक्तिः सा शक्तिरशक्तिम् वारयेतवः तारत्वम् यस्य संस्थाने शब्दे च परिदृश्यते प्रभोः प्रहरणेन्द्रस्य पाञ्चजन्यः स पातु वः यम् सात्त्विकमहङ्कारम् मामनन्त्यक्षसायकम् अव्यात्वश्चक्ररूपस्य तद्धनुः शार्ङ्गधन्वनः आयुधेन्द्रेण येनैव विश्वसर्गो विरच्यते स वः सौदर्शनः कुर्यात् पाशः पाशविमोचनम् विहारो येन देवस्य विश्वक्षेत्रकृषीवलः व्यज्यते तेन सीरेण नासीरविजयोऽस्तु वः आयुधानाम् अहम् वज्रम् इत्यगीयत यः स वः अव्याध्येतीशवज्रोऽसौ अदधीच्यस्थि सम्भवः विश्वसंहृतिशक्तिर्या विश्रुता बुद्धिरूपिणी सा वः सौदर्शनी भूयात् गदप्रशमनी गदा यात्यतिक्षोदशालित्वम् मुसलो येन तेन वः हेतीशमुसलेनाशुभिद्यताम् मोहमौसलम् शूलिदृष्टमनोर्वाच्यो येन शूलयति द्विषः भवताम् तेन भवता त्रिशूलेन विशूलता अस्त्रग्रामस्य कृत्स्नस्य प्रसूतिम् यम् प्रचक्षते सोऽव्यात् सुदर्शनो विश्वम् आयुधैः षोडशायुधः अस्त्रग्रामस्य कृत्स्नस्य प्रसूतिम् यम् प्रचक्षते सोऽव्यात् सुदर्शनो विश्वम् आयुधैः षोडशायुधः श्रीमद्वेङ्कटनाथेन श्रेयसे भूयसे सताम् कृतेयम् आयुधेन्द्रस्य षोडशायुधसंस्तुतिः श्रीमद्वेङ्कटनाथेन श्रेयसे भूयसे सताम् कृतेयम् आयुधेन्द्रस्य षोडशायुधसंस्तुतिः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।